सघोषोद्धार्तराष्ट्राणां हृदयानि व्यधारयतु नभश्च पृथिवीं चैव तुमुलोव्यनुनादयन् सघोषोद्धार्तराष्ट्राणां सघोषोधार्तराष्ट्राणां हृदयानि व्यधारयत् हृदयानि व्यदारयत् हृदयानि व्यदारयत् हृदयानि व्यदारयत् नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव तुमुलोऽव्यनुनादयन् तुमुलोऽव्यनुनादयन् सघोषोद्धार्तराष्ट्राणाम् हृदयानि व्यदारयत् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलोऽव्यनुनादयन् नभश्च पृथिवीं चैव तुमुलोऽनादयन् ಶ್ಲೋಕಾರ್ಥ ಮತ್ತು ಅಭಯಾನಕವಾದ ಶಬ್ದವು ಆಕಾಶ ಮತ್ತು ಪೃಥ್ವಿಯನ್ನು ಮೊಳಗಿಸುತ್ತಾ ದುರ್ಯೋಧನಾದಿಗಳ ಅಂದರೆ ನಿಮ್ಮ ಪಕ್ಷದವರ ಹೃದಯಗಳನ್ನು ಭೇದಿಸಿತು